ओम श्री गणेशाय नमः। श्री गणेश स्तोत्रम्। गणेशं देवदेवेशं ब्रह्मेशमादरात् ध्यायामि सर्वभावज्ञे कुलदेवं सनातनम् तस्य यद्हृदयं देवी गुप्तं सर्वप्रदायकं कथयिष्यामि सर्वज्ञे येन ज्ञास्यसि तं विभुं पुरा ज्ञानाव्रतोऽहं तु तपसि संस्थितोद्भवम् तत्र तपः प्रभावेण यद्यपश्यं गजाननं तस्य दर्शनमात्रेण स्फूर्तिः प्राप्ता मया प्रिये तया गणेश्वरं ज्ञात्वा योगिवन्द्यो भवं मुदा तत्तेऽहं शृणु वक्ष्यामि गणेशहृदयं परं येन गणेशयोगे त्वं निपुणा सम्भविष्यति। गणेशमेकदन्तं च चिन्तामणिं विनायकं धुण्डिराजं मयूरेशं लम्बोदरं गजाननं हेरम्बं वक्रतुण्डं च ज्येष्ठराजं निजस्थितम् आशापूरं तु वरदं विकटं धरणीधरं माङ्गल्येशं सर्वपूज्यं विघ्ननानां नायकं परम् एकविंशतिनामानि गणेशस्य महात्मनः अर्थेन संयुतान्येव हृदयं परिकीर्तितम् अनेन विधिना विप्रा भजन्ते गणनायकम् योगिनः सुखमुख्याश्च मुद्गलाद्या महर्षयः एतत् सर्वं समाख्यातं गुह्यं गणपतिर्मया हृदयं तेन विघ्नेशं तोषयध्वं महर्षयः तथा देहेन्द्रियाद्येषु मुख्यं स्वहृदयं स्मृतं यत्र जीवस्वरूपेण तिष्ठति गणनायकः तथा गणपतेरेतत् हृदयं परिकीर्तितम् अत्र योगपतिः साक्षात् तिष्ठति ब्रह्मनायकः अनेन गणनाथं तु यस्तोष्यति नरोत्तमः स भुक्त्वा सकलान् भोगानन्ते योगभयो भवेत्। गणेशं देवदेवेशं ब्रह्मेशमादरात् ध्यायामि सर्वभावज्ञे कुलदेवं सनातनं
तस्य यद्हृदयं देवी गुप्तं सर्वप्रदायकं कथयिष्यामि सर्वज्ञे येन ज्ञास्यसि तं विभुं पुरा ज्ञानाव्रतोऽहं तु तपसि संस्थितोद्भवं तत्र तपः प्रभावेण यद्यपश्यं गजाननं तस्य दर्शनमात्रेण स्फूर्तिः प्राप्ता मया प्रिये तया गणेश्वरं ज्ञात्वा योगी वन्द्यो भवं मुदा तत्तेऽहं शृणु वक्ष्यामि गणेश हृदयं परं येन गणेशयोगे त्वं निपुणा सम्भविष्यति गणेशमेकदन्तं च चिन्तामणिं विनायकं धुण्डिराजं मयूरेशं लम्बोदरं गजाननं हेरम्बं वक्रतुण्डं च ज्येष्ठराजं निजस्थितम् आशापूरं तु वरदं विकटं धरणीधरं माङ्गल्येशं सर्वपूज्यं विघ्ननानां नायकं परम् एकविंशतिनामानि गणेशस्य महात्मनः अर्थेन संयुतान्येव हृदयं परिकीर्तितम् अनेन विधिना विप्रा भजन्ते गणनायकम् योगिनः सुखमुख्याश्च मुद्गलाद्या महर्षयः एतत् सर्वं समाख्यातं गुह्यं गणपतिर्मया हृदयं तेन विघ्नेशं तोषयध्वं महर्षयः तथा देहेन्द्रियाद्येषु मुख्यं स्वहृदयं स्मृतं यत्र जीवस्वरूपेण तिष्ठति गणनायकः तथा गणपतेरेतत् हृदयं परिकीर्तितम् अत्र योगपतिः साक्षात् तिष्ठति ब्रह्मनायकः अनेन गणनाथं तु यस्तुष्यति नरोत्तमः स भुक्त्वा सकलान् भोगानन्ते योगभयो भवेत् गणेशं देवदेवेशं ब्रह्मेशमादरात् ध्यायामि सर्वभावज्ञे कुलदेवं सनातनं तस्य यद्हृदयं देवी गुप्तं सर्वप्रदायकं कथयिष्यामि सर्वज्ञे येन ज्ञास्यसि तं विभुं पुरा ज्ञानाव्रतोऽहं तु तपसि संस्थितोद्भवं
तत्र तपः प्रभावेण यद्यपश्यं गजाननं तस्य दर्शनमात्रेण स्फूर्तिः प्राप्ता मया प्रिये तया गणेश्वरं ज्ञात्वा योगी वन्द्यो भवं मुदा तत्तेऽहं शृणु वक्ष्यामि गणेश हृदयं परं येन गणेशयोगे त्वं निपुणा सम्भविष्यति गणेशमेकदन्तं च चिन्तामणिं विनायकं धुण्डिराजं मयूरेशं लम्बोदरं गजाननं हेरम्बं वक्रतुण्डं च ज्येष्ठराजं निजस्थितम् आशापूरं तु वरदं विकटं धरणीधरं माङ्गल्येशं सर्वपूज्यं विघ्ननानां नायकं परम् एकविंशतिनामानि गणेशस्य महात्मनः अर्थेन संयुतान्येव हृदयं परिकीर्तितम् अनेन विधिना विप्रा भजन्ते गणनायकम् योगिनः सुखमुख्याश्च मुद्गलाद्या महर्षयः एतत् सर्वं समाख्यातं गुह्यं गणपतिर्मया हृदयं तेन विघ्नेशं तोषयध्वं महर्षयः तथा देहेन्द्रियाद्येषु मुख्यं स्वहृदयं स्मृतम् यत्र जीवस्वरूपेण तिष्ठति गणनायकः तथा गणपतेरेतत् हृदयं परिकीर्तितम् अत्र योगपतिः साक्षात् तिष्ठति ब्रह्मनायकः अनेन गणनाथं तु यस्तुष्यति नरोत्तमः स भुक्त्वा सकलान् भोगानन्ते योगभयो भवेत् गणेशं देवदेवेशं ब्रह्मेशमादरात् ध्यायामि सर्वभावज्ञे कुलदेवं सनातनं तस्य यद्हृदयं देवी गुप्तं सर्वप्रदायकं कथयिष्यामि सर्वज्ञे येन ज्ञास्यसि तं विभुं पुरा ज्ञानाव्रतोऽहं तु तपसि संस्थितोद्भवम् तत्र तपः प्रभावेण यद्यपश्यं गजाननं तस्य दर्शनमात्रेण स्फूर्तिः प्राप्ता मया प्रिये तया गणेश्वरं ज्ञात्वा योगी वन्द्यो भवं मुदा
तत्तेऽहं शृणु वक्ष्यामि गणेशहृदयं परं येन गणेशयोगे त्वं निपुणा सम्भविष्यति। गणेशमेकदन्तं च चिन्तामणिं विनायकं धुण्डिराजं मयूरेशं लम्बोदरं गजाननं हेरम्बं वक्रतुण्डं च ज्येष्ठराजं निजस्थितम् आशापूरं तु वरदं विकटं धरणीधरं माङ्गल्येशं सर्वपूज्यं विघ्ननानां नायकं परम् एकविंशतिनामानि गणेशस्य महात्मनः अर्थेन संयुतान्येव हृदयं परिकीर्तितम् अनेन विधिना विप्रा भजन्ते गणनायकम् योगिनः सुखमुख्याश्च मुद्गलाद्या महर्षयः एतत् सर्वं समाख्यातं गुह्यं गणपतिर्मया हृदयं तेन विघ्नेशं तोषयध्वं महर्षयः तथा देहेन्द्रियाद्येषु मुख्यं स्वहृदयं स्मृतम् यत्र जीवस्वरूपेण तिष्ठति गणनायकः तथा गणपतेरेतत् हृदयं परिकीर्तितम् अत्र योगपतिः साक्षात् तिष्ठति ब्रह्मनायकः अनेन गणनाथं तु यस्तुष्यति नरोत्तमः स भुक्त्वा सकलान् भोगानन्ते योगभयो भवेत्। गणेशं देवदेवेशं ब्रह्मेशमादरात् ध्यायामि सर्वभावज्ञे कुलदेवं सनातनं तस्य यद्हृदयं देवी गुप्तं सर्वप्रदायकं कथयिष्यामि सर्वज्ञे येन ज्ञास्यसि तं विभुं पुरा ज्ञानाव्रतोऽहं तु तपसि संस्थितोद्भवम् तत्र तपः प्रभावेण यद्यपश्यं गजाननं तस्य दर्शनमात्रेण स्फूर्तिः प्राप्ता मया प्रिये तया गणेश्वरं ज्ञात्वा योगिवन्द्यो भवं मुदा तत्तेऽहं शृणु वक्ष्यामि गणेशहृदयं परं येन गणेशयोगे त्वं निपुणा सम्भविष्यति। गणेशमेकदन्तं च चिन्तामणिं विनायकं
धुण्डिराजं मयूरेशं लम्बोदरं गजाननं हेरम्बं वक्रतुण्डं च ज्येष्ठराजं निजस्थितम् आशापूरं तु वरदं विकटं धरणीधरं माङ्गल्येशं सर्वपूज्यं विघ्ननानां नायकं परम् एकविंशतिनामानि गणेशस्य महात्मनः अर्थेन संयुतान्येव हृदयं परिकीर्तितम् अनेन विधिना विप्रा भजन्ते गणनायकम् योगिनः सुखमुख्याश्च मुद्गलाद्या महर्षयः एतत् सर्वं समाख्यातं गुह्यं गणपतिर्मया हृदयं तेन विघ्नेशं तोषयध्वं महर्षयः तथा देहेन्द्रियाद्येषु मुख्यं स्वहृदयं स्मृतम् यत्र जीवस्वरूपेण तिष्ठति गणनायकः तथा गणपतेरेतत् हृदयं परिकीर्तितम् अत्र योगपतिः साक्षात् तिष्ठति ब्रह्मनायकः अनेन गणनाथं तु यस्तुष्यति नरोत्तमः स भुक्त्वा सकलान् भोगानन्ते योगभयो भवेत् गणेशं देवदेवेशं ब्रह्मेशमादरात् ध्यायामि सर्वभावज्ञे कुलदेवं सनातनं तस्य यद्हृदयं देवी गुप्तं सर्वप्रदायकं कथयिष्यामि सर्वज्ञे येन ज्ञास्यसि तं विभुं पुरा ज्ञानाव्रतोऽहं तु तपसि संस्थितोद्भवम् तत्र तपः प्रभावेण यद्यपश्यं गजाननं तस्य दर्शनमात्रेण स्फूर्तिः प्राप्ता मया प्रिये तया गणेश्वरं ज्ञात्वा योगिवन्द्यो भवं मुदा तत्तेऽहं शृणु वक्ष्यामि गणेशहृदयं परं येन गणेशयोगे त्वं निपुणा सम्भविष्यति गणेशमेकदन्तं च चिन्तामणिं विनायकं धुण्डिराजं मयूरेशं लम्बोदरं गजाननं हेरम्बं वक्रतुण्डं च ज्येष्ठराजं निजस्थितम् आशापूरं तु वरदं विकटं धरणीधरं माङ्गल्येशं
गणेशं सर्वपूज्यं विघ्ननानां नायकं परम् एकविंशति नामानि गणेशस्य महात्मनः अर्थेन संयुतान्येव हृदयं परिकीर्तितम् अनेन विधिना विप्रा भजन्ते गणनायकम् योगिनः सुखमुख्याश्च मुद्गलाद्या महर्षयः एतत् सर्वं समाख्यातं गुह्यं गणपतिर्मया हृदयं तेन विघ्नेशं तोषयध्वं महर्षयः तथा देहेन्द्रियाद्येषु मुख्यं स्वहृदयं स्मृतम् यत्र जीवस्वरूपेण तिष्ठति गणनायकः तथा गणपतेरेतत् हृदयं परिकीर्तितम् अत्र योगपतिः साक्षात् तिष्ठति ब्रह्मनायकः अनेन गणनाथं तु यस्तुष्यति नरोत्तमः स भुक्त्वा सकलान् भोगानन्ते योगभयो भवेत् गणेशं देवदेवेशं ब्रह्मेशमादरात् ध्यायामि सर्वभावज्ञे कुलदेवं सनातनं तस्य यद्हृदयं देवी गुप्तं सर्वप्रदायकं कथयिष्यामि सर्वज्ञे येन ज्ञास्यसि तं विभुं पुरा ज्ञानाव्रतोऽहं तु तपसि संस्थितोद्भवम् तत्र तपः प्रभावेण यद्यपश्यं गजाननं तस्य दर्शनमात्रेण स्फूर्तिः प्राप्ता मया प्रिये तया गणेश्वरं ज्ञात्वा योगिवन्द्यो भवं मुदा तत्तेऽहं शृणु वक्ष्यामि गणेश हृदयं परं येन गणेशयोगे त्वं निपुणा सम्भविष्यति गणेशमेकदन्तं च चिन्तामणिं विनायकं धुण्डिराजं मयूरेशं लम्बोदरं गजाननं हेरम्बं वक्रतुण्डं च ज्येष्ठराजं निजस्थितम् आशापूरं तु वरदं विकटं धरणीधरं माङ्गल्येशं सर्वपूज्यं विघ्ननानां नायकं परम् एकविंशति नामानि गणेशस्य महात्मनः अर्थेन संयुतान्येव हृदयं परिकीर्तितम्
अनेन विधिना विप्रा भजन्ते गणनायकम् योगिनः सुखमुख्याश्च मुद्गलाद्या महर्षयः एतत् सर्वं समाख्यातं गुह्यं गणपतिर्मया हृदयं तेन विघ्नेशं तोषयध्वं महर्षयः तथा देहेन्द्रियाद्येषु मुख्यं स्वहृदयं स्मृतं यत्र जीवस्वरूपेण तिष्ठति गणनायकः तथा गणपतेरेतत् हृदयं परिकीर्तितम् अत्र योगपतिः साक्षात् तिष्ठति ब्रह्मनायकः अनेन गणनाथं तु यस्तुष्यति नरोत्तमः स भुक्त्वा सकलान् भोगानन्ते योगभयो भवेत् गणेशं देवदेवेशं ब्रह्मेशमादरात् ध्यायामि सर्वभावज्ञे कुलदेवं सनातनं तस्य यद्हृदयं देवी गुप्तं सर्वप्रदायकं कथयिष्यामि सर्वज्ञे येन ज्ञास्यसि तं विभुं पुरा ज्ञानाव्रतोऽहं तु तपसि संस्थितोद्भवम् तत्र तपः प्रभावेण यद्यपश्यं गजाननं तस्य दर्शनमात्रेण स्फूर्तिः प्राप्ता मया प्रिये तया गणेश्वरं ज्ञात्वा योगिवन्द्यो भवं मुदा तत्तेऽहं शृणु वक्ष्यामि गणेशहृदयं परं येन गणेशयोगे त्वं निपुणा सम्भविष्यति गणेशमेकदन्तं च चिन्तामणिं विनायकं धुण्डिराजं मयूरेशं लम्बोदरं गजाननं हेरम्बं वक्रतुण्डं च ज्येष्ठराजं निजस्थितम् आशापूरं तु वरदं विकटं धरणीधरं माङ्गल्येशं सर्वपूज्यं विघ्ननानां नायकं परम् एकविंशतिनामानि गणेशस्य महात्मनः अर्थेन संयुतान्येव हृदयं परिकीर्तितम् अनेन विधिना विप्रा भजन्ते गणनायकम् योगिनः सुखमुख्याश्च मुद्गलाद्या महर्षयः एतत् सर्वं समाख्यातं गुह्यं गणपतिर्मया
हृदयं तेन विघ्नेशं तोषयध्वं महर्षयः तथा देहेन्द्रियाद्येषु मुख्यं स्वहृदयं स्मृतं यत्र जीवस्वरूपेण तिष्ठति गणनायकः तथा गणपतेरेतत् हृदयं परिकीर्तितम् अत्र योगपतिः साक्षात् तिष्ठति ब्रह्मनायकः अनेन गणनाथं तु यस्तुष्यति नरोत्तमः स भुक्त्वा सकलान् भोगानन्ते योगभयो भवेत्। श्रीगणेशस्तोत्रम् श्रीगणेशार्पणमस्तु। ॐ श्रीगणेशाय नमः।